नमः सर्वेभ्यः शुभ सायं सर्वे शृण्वन्तः सन्ति इति भावयामि। अद्यतनकक्षां प्रति स्वागतम्। वयम् अद्यतनकक्षायाः आरम्भं कुर्मः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। कथावल्लरी पुस्तकस्य तद् वयं दृष्टवन्तः। पुस्तकम् अहं ह्यः दर्शितवती। अत्र सप्तकथाः अस्माभिः श्रुताः। ह्यस्तनकथा आसीत् दुष्टैः सह वासः इति। अद्यतनकथा अस्ति अष्टमकथा। आहत्य अस्मिन् पुस्तके 10 कथाः सन्ति। अद्यतनम् अष्टमी कथा सत्यान्नास्ति परो धर्मः इति। प्रथम पृष्ठं वयं पश्यामः। आसीत् पुरा कश्चित् सत्यव्रतो नाम महाराजः। सत्यान्नास्ति परो धर्मः इति कथायाः शीर्षकम्। आसीत् पुरा कश्चित् सत्यव्रतो नाम महाराजः। सः स्वयमेव जीवितधर्मं स्वीकृत्य जीवितलक्ष्यं च समाचरन् सर्वेषाम् आदर्शो व्यराजत। एकदा ब्राह्ममुहूर्ते शयनाद् उत्थाय नदीस्नानार्थं प्रस्थितः सिंहद्वारसमीपे काञ्चित् सुन्दरीं सवेगं बहिर्गच्छन्तीं दृष्ट्वा पृष्टवान् एव, अयि सुन्दरी, का त्वं राजभवनात् किमर्थं निर्गच्छसि इति। कस्यचित् महाराजस्य कथा। महाराजस्य नाम अस्ति सत्यव्रतः। आसीत् पुरा, पुरा इत्युक्ते बहु पूर्वं, पुरातनकाले इत्यर्थः। पुरा आसीत्, कः आसीत्? कश्चित् सत्यव्रतो नाम महाराजः आसीत्। सर्वं प्राचीन संस्कृत शैली। अन्य भाषायां चेत् वयम् आसीत् इति नयामः। महाराजः कश्चित् सत्यव्रतो महाराजः आसीत् इति वदामः। एवमपि वक्तुं शक्यते। आसीत् पुरा कश्चित् सत्यव्रतो नाम महाराजः। सः सत्यमेव जीवितधर्मं स्वीकृत्य जीवितलक्ष्यं च समाचरन् सर्वेषाम् आदर्शो व्यराजत। स राजः किं करोति स्म? तस्य जीवने सत्यमेव लक्ष्यं, सत्यमेव वक्तव्यम्, असत्यं न वक्तव्यम् इति तस्य जीवनस्य लक्ष्यम्। अतः एव अस्ति सत्यमेव जीवितधर्मं। धर्मम् इत्युक्ते कर्तव्यमेव। जीवितं जीवनं जीवितधर्मं स्वीकृत्य जीवितलक्ष्यं, तदेव जीवितलक्ष्यं समाचरन्, सम्यक् आचरन्, सत्यमेव आचरन् सर्वेषाम् आदर्शो व्यराजत। सर्वेषाम् इत्युक्ते अत्र सर्वेषां राजानाम् अथवा सर्वेषां प्रजानां जनानाम् इति यत्किमपि भवितुमर्हति। सर्वेषाम् आदर्शभूतः आसीत् सः। व्यराजत, व्यराजत इति क्रियापदं राजते स्म। वि अराजत, राजते, राजते इति क्रियापदस्य भूतकालः लङ्लकारः, तद् अराजत इति भवति। वि अराजत व्यराजत इति यण् सन्धिः। कः व्यराजत? सत्यव्रतः नाम राजा सत्यमेव जीवितलक्ष्यं कुर्वन् सः सर्वेषाम् आदर्शभूतः आसीत्। तादृशः राजा व्यराजत, राजते स्म। एकदा ब्राह्ममुहूर्ते शयनाद् उत्थाय नदीस्नानार्थं प्रस्थितः सिंहद्वारसमीपे काञ्चित् सुन्दरीं सवेगं निर्गच्छन्तीं दृष्ट्वा पृष्टवान् एव। एकस्मिन् दिने किम् अभवत्? एकदा ब्राह्ममुहूर्ते, प्रातः वदामः खलु, शीघ्रं, ब्राह्मी मुहूर्त इति बहु प्रसिद्धं, बहु शीघ्रं। वयं तु ब्राह्ममुहूर्ते बहवः वयं न उत्तिष्ठामः एव। ब्राह्ममुहूर्ते शयनाद् उत्थाय नदीस्नानार्थं प्रस्थितः सः इत्यर्थः। सः सिंहद्वारसमीपे, तत्र एक मुख्यद्वारसमीपे काञ्चित् सुन्दरीं सवेगं बहिर्गच्छन्तीम्, एषः नदीस्नानार्थं प्रस्थितः सत्यव्रत राजा। तस्मिन् समये
काचित् सुन्दरी, काञ्चित् सुन्दरी, सुन्दरीम् इत्युक्ते तद् द्वितीया एकवचनं, सुन्दरीम् इति अस्ति, अत एव काञ्चित्, कं काम् इति भवति खलु, का कां कया इति, काञ्चित् सुन्दरीं सवेगं वेगेन बहिर्गच्छन्तीं, बहिः गच्छन्ती अस्ति, तां दृष्ट्वा पृष्टवान् एवम्, एवं पृष्टवान्। कः पृष्टवान्? सत्यव्रतराजा पृष्टवान्, अयि सुन्दरी, का त्वं राजभवनात् किमर्थं निर्गच्छसि? भवती का किमर्थम् इतः निर्गच्छसि? किमर्थं, किं निमित्तं निर्गच्छसि इति सः पृष्टवान्। कः पृष्टवान्? सत्यव्रतनाम राजा पृष्टवान्, किमर्थं निर्गच्छीस् इति। अग्रिम पृच्छ पश्यामः। सा प्राह, सः पृष्टवान् खलु किमर्थं निर्गच्छसि इति, तदा सा वदति, सा सुन्दरी वदति किमर्थम् इति, सा वदति, सा प्राह, प्र आह, सा वदति इत्यर्थः। सा वदति, भो महाराजा, धनलक्ष्मीः, स्वस्य परिचयं वदति, अहं धनलक्ष्मीः अस्मि, चिरात् तवैव भवनं मया मम निवासाय अङ्गीकृतम्, अधुना अहं भवनमिदं विहाय गन्तुमिच्छामि, कृपया मे अनुमतिं देहि। तस्याः वचनानि श्रुत्वा साधु साधु भवती यथामति गच्छतु पुनर्दर्शनाय इति सविनयं प्राह। परस्मिन् क्षणे महाराजः सत्यव्रतः पुरुषमेकं गच्छन्तं दृष्टवान्। पुनरपि पठामः। सत्यव्रतः राजा पृष्टवान्, भवती का, हे सुन्दरी, का त्वं किमर्थं राजभवनात् निर्गच्छसि इति पृष्टवान्। तदा सा वदति, भो महाराजा, अहं धनलक्ष्मीः अस्मि, जानीमः वयं धनलक्ष्मीः इति, चिरात् तवैव भवनं मया मम निवासाय अङ्गीकृतम्। चिरात् इत्युक्ते बहुकालात् इत्यर्थः, पूर्वमपि आगतं, चिरम् इत्युक्ते बहुकालं। चिरात् तव एव, अत्र चिरात् तव एव, तव एव तवैव इति वृद्धिसन्धिः, चिरात् तवैव इति केवलम् अक्षरयोजनं। चिरात् तवैव भवनं मया मम निवासाय अङ्गीकृतं, बहुकालात् भवतः भवने अहं निवासं कुर्वती आसम् इत्यर्थः, अङ्गीकृतम्। अधुना, अधुना इत्युक्ते इदानीम्, अहं भवनमिदं विहाय गन्तुमिच्छामि, एतद् भवनं विहाय, विहाय इत्युक्ते त्यक्त्वा, गन्तुम् इच्छामि, कृपया मे अनुमतिं देहि, कृपया दयया मे इत्युक्ते मह्यम् अनुमतिं देहि, कृपया अनुमतिं ददातु, देहि इत्युक्ते ददातु। तस्याः वचनानि श्रुत्वा साधु साधु भवती यथामति गच्छतु पुनर्दर्शनाय इति सविनयं प्राह। सः महाराजः किम् उक्तवान्? यदा अनुमतिं ददातु इति सा उक्तवती, तस्याः वचनानि श्रुत्वा साधु साधु इत्युक्ते उत्तमम् उत्तमं, भवती यथामति, यथामति इत्युक्ते यथा इच्छति, भवत्याः मत्यनुगुणं, बुद्ध्यनुसारम् इत्यर्थः। गच्छतु पुनर्दर्शनाय, पुनर्दर्शनाय इत्युक्ते पुनर्विलामः इति वदामः खलु वयं, तथार्थः। पुनर्दर्शनाय, पुनर्विलामः, अस्तु गच्छतु इति सविनयं प्राह। सविनयं प्राह इत्युक्ते वदति इत्यर्थः। आह। तस्मिन् क्षणे महाराजः सत्यव्रतः पुरुषमेकं गच्छन्तं दृष्टवान्। आरम्भे एषा सुन्दरी गतवती, सा सुन्दरी आसीत् धनलक्ष्मीः। अहम् अत्रैव आसम् एतावन्ति दिनानि, इदानीं गन्तुमिच्छामि, अनुमतिं ददातु इति अवदत्। सः अस्तु भवती गच्छतु पुनर्मिलामः इति उक्तवान्। अनुक्षणं, परस्मिन् क्षणे महाराजः सत्यव्रतः पुरुषमेकं, पुरुषमेकम् इत्युक्ते एकं पुरुषं गच्छन्तं दृष्टवान्। अत्र गच्छन्तम् इति
पुरुषम् इत्यस्य विशेषणं गच्छन्तम् एकं पुरुषं दृष्टवान् इत्यर्थः। पुरुषमेकं गच्छन्तं दृष्टवान्, एकः पुरुषः बहिर्गच्छन् आसीत्, तस्याः धनलक्ष्म्याः निर्गमनानन्तरं तं दृष्टवान्। कः दृष्टवान्? महाराजः दृष्टवान्। महाराजस्य नाम किम्? सः गच्छन्तं पुरुषं दृष्टवान्। यथा धनलक्ष्मी गतवती तदनन्तरं पुरुषं गच्छन्तं दृष्टवान्। तदनन्तरं तदा तं पुरुषम् आहूय अयि अयि भोः कस्त्वं कुतो मम भवनं त्यक्त्वा गच्छसि? महाराजा, मम नाम त्यागः। धने निष्क्रान्ते त्यागस्य कथं योगः? अतो मया अपि गन्तुमेव सङ्कल्पितम्। ममापि प्रयच्छतु निर्गमनानुमतिं कृपया भवान् इति स पुरुषः उक्तवान्। महाराजः तमपि झटिति निर्गन्तुम् अङ्गीचकार। किमभवत्? आदौ धनलक्ष्मीः गतवती, सुन्दरी गच्छन्ती आसीत्। तं पृष्टवान् सत्यव्रतः, का भवति इति पृष्टवान्। सा उक्तवती, भवतः निवासे आसं, गन्तुमिच्छामि इति। अस्तु इति उक्त्वा सः प्रेषितवान्। अपरक्षणे अयं पुरुषः गच्छन् अस्ति, पुल्लिङ्ग एतत्। तदा तं पुरुषम् आहूय अयि भोः कस्त्वं कुतो मम भवनं त्यक्त्वा गच्छसि? महाराज, मम नाम त्यागः। धने निष्क्रान्ते त्यागस्य कथं योगः? अतो मयापि गन्तुमेव सङ्कल्पितम् इति। तदा तं पुरुषम् आहूय यः गच्छन् आसीत् पुरुषः, तं पुरुषम् आहूय अयि भोः कस्त्वं, कः त्वम् इत्यर्थः, कस्त्वं कुतो मम भवनं त्यक्त्वा गच्छसि? मम भवनं त्यक्त्वा कुतः इत्युक्ते अत्र फ्रॉम वेर इति आङ्ग्लभाषायाम् एल्लिन्द इति किं, कुत्र, कति, कदा, कुतः इति। अत्र कुतः इत्यस्य अर्थः किमर्थम् इत्यर्थे। एतद् कुतो मम भवनं त्यक्त्वा गच्छति इत्युक्ते किमर्थम् इत्यर्थः। किमर्थम् इत्यपि अर्थे कुतः इति पदमस्ति। कुतो मम भवनं त्यक्त्वा गच्छसि इति पृष्टवान्। कः पृष्टवान्? महाराजः। सदा सः वदति, सः पुरुषः वदति, महाराज, मम नाम त्यागः। पुल्लिङ्गे अस्ति, पश्यतु। अतएव पूर्वं पुरुष इत्युक्तं। मम नाम त्यागः। धने निष्क्रान्ते त्यागस्य कथं योगः? पूर्वं धनलक्ष्मी गतवती खलु, अतएव वदति धने निष्क्रान्ते त्यागस्य कथं योगः? त्यागस्य उपस्थित्या किं प्रयोजनम्? कथं योगः इत्युक्ते तथा अर्थः। धने निष्क्रान्ते, धने गतवती सति, धने गते सति त्यागस्य अत्र किं कार्यम्? अतो मयापि गन्तुमेव सङ्कल्पितम्, अतः अहमपि गच्छामि एव इति निश्चितवान्। मया सङ्कल्पितं, मया निश्चयः कृतः। ममापि प्रयच्छतु निर्गमन अनुमतिं कृपया भवान्। यद्यपि सः प्रस्थितः, तथापि एषः शिष्टाचारः। ममापि प्रयच्छतु निर्गमन अनुमतिं कृपया भवान्। भवान् कृपया ममापि निर्गमन अनुमतिं प्रयच्छतु इति एवं अन्वयक्रमः, वाक्यस्य अन्वयक्रमः। भवान् कृपया ममापि निर्गमन अनुमतिं प्रयच्छतु। निर्गमनाय, इतः गमनाय अनुमतिं प्रयच्छतु इत्युक्ते ददातु इति कः उक्तवान्? त्यागः उक्तवान्। पृष्टवान् राजानम् इति सः पुरुषः उक्तवान्। इति सः पुरुषः इति अस्ति, तन्नाम सः त्यागः। महाराजः तमपि झटिति निर्गन्तुम् अङ्गीचकार। झटिति इत्युक्ते तत्क्षणम्। अस्तु, गच्छतु भवान्। निर्गन्तुम् इत्युक्ते निर्गमनाय, बहिर्गमनाय अङ्गीचकार नाम अङ्गीकृतवान् इत्यर्थः। पूर्वमपि एतादृशम् आगतम्।
चकार इत्युक्ते लिट् लकारः, अङ्गीचकार इत्युक्ते अङ्गीकृतवान्। कस्य निर्गमने अङ्गीकृतवान्? त्यागस्य निर्गमने महाराजः अङ्गीकृतवान्। एषः पृष्टवान् ममापि प्रयच्छतु, प्रयच्छतु इत्युक्ते ददातु, ददाति इत्यस्य समानार्थकपदं यच्छति इति। अहमपि गन्तुमिच्छामि, धनं नास्ति खलु, धनलक्ष्मी गतवती, अतः मम उपस्थित्या किं प्रयोजनम्, अहमपि अनुमतिं ददातु इति सः झटिति सः पृष्टवान्। एषः झटिति महाराजः अङ्गीकृतवान्। समनन्तरं कश्चित्, इदानीम् एतद् विषयद्वयम् अभवत्। आरम्भे धनलक्ष्मी गतवती, अनन्तरं त्यागः गतवान्। इदानीं किं पश्यामः? समनन्तरं कश्चित् सुन्दरः पुरुषः निर्गमनकर्मणि मग्नमनाः महाराजेन वीक्षितो अभवत्। आश्चर्यमग्नो महाराजः तं सम्बोध्य, को भवान्, किमर्थं मम भवनं विहाय गन्तुं प्रवृत्तः इति अपृच्छत्। महाराजा, अहं सदाचारः, यत्र नास्ति धनं, यत्र नास्ति त्यागः, तत्र सदाचारः कथं वर्तेत? अतः अहम्, अतोऽहं, पूर्वरूपसन्धिः, अतोऽहं निर्ग इति समाधाय महाराजसम्मतिं च प्राप्य सोऽपि यथेच्छं गतः, यथा इच्छा यथेच्छं गतः। आदौ धनलक्ष्मीः गतवती, द्वितीयवारं त्यागः गतवान्, अधुना इदानीं समनन्तरं कश्चित् सुन्दरः पुरुषः निर्गमनकर्मणि, निर्गमनकर्मणि इत्युक्ते गमनकार्यं, गमनकार्ये कर्मणि इति सप्तमी विभक्ति, कर्मणि मग्नमनाः, मग्नं मनः यस्य सः मग्नमनाः इति बहुव्रीहि समासः, पुरुषस्य विशेषणम् एतद्। मग्नं मनः यस्य सः इत्युक्ते तस्मिन् सः मग्नः इति। सः महाराजेन वीक्षितः अभवत्, महाराजः तं वीक्षितवान्, दृष्टवान् इत्यर्थः। महाराज कञ्चित् सुन्दरं पुरुषं दृष्टवान्, सः बहिर्गच्छन् आसीत्, दृष्टवान्। आश्चर्यमग्नः महाराजः तं सम्बोध्य, को भवान्, किमर्थं मम भवनं विहाय गन्तुं प्रवृत्तः इति अपृच्छत्। राजा पृच्छति, आश्चर्यमग्नः महाराजः, एषः किमर्थं गच्छति मम भवनात् इति। द्वौ गतौ, एतावता द्वौ गतौ आल्रेडि, अतः किमर्थं इति तस्य आश्चर्यं। महाराजः तं सम्बोध्य, को भवान्, को भवान् इत्युक्ते कः भवान्, किमर्थं मम भवनं विहाय, विहाय इत्युक्ते त्यक्त्वा, गन्तुं प्रवृत्तः, प्रवृत्तः इत्युक्ते उद्युक्तः, गन्तुमिच्छति इति अपृच्छत्। इति अपृच्छत् इत्यपृच्छत्। प्रायः एतादृश सवर्णदीर्घसन्धि, गुणसन्धि, यण्सन्धि सामान्यज्ञानम् अस्ति इति अहं भावयामि। इति अपृच्छत् इत्यपृच्छत् यण्सन्धिः इति पृष्टवान्। कः पृष्टवान्? महाराजः सत्यव्रतः पृष्टवान्। महाराज, अहं सदाचारः, यत्र नास्ति धनं, यत्र नास्ति त्यागः, तत्र सदाचारः कथं वर्तेत? इदानीं यः गन्तुम् उद्युक्तः अस्ति तस्य नाम सदाचारः। सदाचारः इत्युक्ते तस्य नाम एव उत्तम आचारः इत्यर्थः। आरम्भे धनलक्ष्मी, द्वितीयं त्यागः, अधुना सदाचारः। सः वदति, यत्र नास्ति धनं, यत्र धनं नास्ति तन्नाम धनलक्ष्मीः नास्ति, यत्र नास्ति त्यागः, यत्र त्यागः नास्ति, त्यागः इत्युक्ते त्यागबुद्धिः तद्, यत्र तत्र तस्मिन् स्थले सदाचारः कथं वर्तेत? कथं वर्तेत इत्युक्ते कथं तिष्ठेत्, कथं स्थातुमर्हति? धनं त्यागः उभौ अस्ति चेदेव मम अत्र उपस्थित्या प्रयोजनम्। अतः तौ उभौ न स्तः इदानीम्, अहं किमर्थम् अत्र तिष्ठामि? अतः अहं निर्गच्छामि इति समाधाय महाराजसम्मतिं, सम्मति इत्युक्ते अनुमतिं च प्राप्य सोऽपि यथेच्छं
गतः। यथेच्छम् इत्युक्ते यथा इच्छा, इच्छानुसारं सः गतः। कः गतः? सदाचारः गतः। इदानीं कथा किम् अभवत्? सत्यव्रतः वस्तुतः सः सत्यमेव लक्ष्यीकृत्य जीवन् अस्ति। तस्य भवने एते सर्वे सन्ति। धनलक्ष्मी अस्ति, त्यागः अस्ति, सदाचारः अस्ति, अग्रे आगच्छन्ति, अग्रे कीर्तिः अस्ति, सत्यम् अस्ति, सर्वे निर्गच्छन्तः सन्ति। एते त्रयः इदानीं निर्गताः। के निर्गताः? आदौ लक्ष्मीः, अनन्तरं त्यागः, अनन्तरं सदाचारः। सः अनुमतिं स्वीकृत्य यथेच्छं गतः। अहमपि निर्गच्छामि इति यथेच्छं गतः। द्वित्रिक्षणाभ्यन्तरे एव काञ्चित् दिव्यां गच्छन्तीम्, एवं त्रयः यदा गताः, राजा पश्यन्नेव अस्ति प्रातः। स इदानीं पश्यति। द्वित्रिक्षणाभ्यन्तरे एव काञ्चित् दिव्यां गच्छन्तीं विलोक्य विभ्रान्तो महाराजः, का त्वं कान्ते, तव निर्गमनकारणं किम् इति पृष्टवान्। सा अब्रवीत्, अहं कीर्तिः महाराजा, भवान् त्यक्त धन त्याग सदाचारः। एवं स्थिते भवतः समीपे कथं कीर्तिरहं निवसामि? अतो मम निर्गमनम् अनुजानीहि। महाराजोऽपि अङ्गीचकार। महाराजः अपि अस्तु इति अङ्गीचकार, अङ्गीकृतवान्। पूर्वमपि एतदागतम्, अङ्गीचकार इति महाराजः अङ्गीकृतवान्। एवं च इदानीं किम् अभवत्? आदौ धनलक्ष्मीः गतवती, अनन्तरं त्यागः अगच्छत्, गतवान्, तदनन्तरं सदाचारः गतवान्, इदानीं चतुर्थी इयं। द्वित्रिक्षणाभ्यन्तरे एव काञ्चित् दिव्यां, दिव्या इत्युक्ते सुन्दरी इत्यर्थः। वस्तुतः देवलोके भवा दिव्या, दिव्यां गच्छन्तीं विलोक्य विभ्रान्तः। विभ्रान्तः इत्युक्ते किञ्चित् भ्रान्तः, किमिदं प्रचलति, एवं कश्चन गच्छन् अस्ति इति विभ्रान्तः महाराजः, का त्वं कान्ते, तव निर्गमनकारणं किम् इति पृष्टवान्। हे कान्ते इत्युक्ते सुन्दरी इत्यर्थः। त्वं का, तव निर्गमनकारणं किम्, किमर्थं त्वं गच्छन्ती असि इति पृष्टवान्। कः पृष्टवान्? महाराजः सत्यव्रतः पृष्टवान्। सा अब्रवीत्, अब्रवीत् इत्युक्ते सा अवदत् इत्यर्थः। अर्थः समानः, क्रियापदं भिन्नं। सा अब्रवीत्, ब्रवीति इत्यस्य लङ्लकारः भूतकालः। सा अब्रवीत्, सा उक्तवती, अहं कीर्तिः महाराजा, मम नाम कीर्तिः इति, भवान् त्यक्त धन त्याग सदाचारः। अत्र त्यक्तं धनं त्यागः सदाचारः, येन सः त्यक्तधनत्याग सदाचारः इति बहुव्रीहिसमासः भवति। भवता इदानीं किं किं त्यक्तं? धनं त्यक्तं, त्यागः त्यक्तः, सदाचार त्यक्तः इति वदन्ती अस्ति। अहं कीर्तिः अस्मि, भवान् एतादृशः त्यक्तधनत्याग सदाचारः इत्युक्ते भवता धनं त्यक्तं, त्यागः त्यक्तः, सदाचारः त्यक्तः। एवं स्थिते, एवं सति भवतः समीपे कथं कीर्तिः अहं निवसामि? कीर्तिरहम् इति अस्ति अत्र। कीर्तिरहं, कीर्तिः अहं, कीर्तिरहम् इति विसर्गसन्धिः। विसर्गलोपात् अत्र रेफः आगच्छति, रकारः। कीर्तिरहं कथं निवसामि? एते सर्वे न सन्ति, अहमपि वासं कर्तुं न शक्नोमि। अतो मम निर्गमनम् अनुजानीहि। अनुजानीहि इत्युक्ते अनुमन्यताम्, अनुमतिं ददातु। अनुजानीहि, त्वम् अनुजानीहि इत्यर्थः। महाराजोऽपि तथा, तथा इत्युक्ते अस्तु, ओके इति अङ्गीकार, अङ्गीकृतवान्। इदानीमतः चत्वारः गताः स्मरामः वयम्। आदौ धनलक्ष्मीः, अनन्तरं त्यागः, अनन्तरं सदाचारः, अधुना कीर्तिः। एवं चत्वारः ततः निर्गताः। कुतः निर्गताः? महाराजस्य भवनात्
निर्गताः। महाराजोऽपि तथा इति अङ्गीचकार। तदनन्तरं दिव्यपुरुषः कश्चित् तं प्रदेशं स्वरोचिभिः अलञ्चकार। तं दृष्ट्वा प्रभुः अपृच्छत् प्रभुरपृच्छत् प्रभुः अपृच्छत् प्रभुरपृच्छत् अपृच्छत् पृष्टवान् विसर्गसन्धिः प्रभुः अपृच्छत् प्रभुरपृच्छत्। प्रभुः इत्युक्ते राजा। अयि भोः को भवान् किमर्थं गच्छति इति। महाराजा धनं गतं त्यागोऽपि गतः सदाचारोऽपि नास्ति कीर्तिरपि निर्गता अतः सत्यनामकेन मया अत्र किमर्थं स्थातव्यम् एकाकी भूत्वा कथं वसेयम् अतः मामपि गन्तुम् अनुजानीहि इति सः पुरुषः उक्तवान्। एवं स्मरामः धनं गतं धनं नाम धनलक्ष्मीः गता त्यागः गतः सदाचारः गतः कीर्तिः। इदानीम् एषः सत्यनामकः सत्यम् इति अस्य महाराजस्य नाम एव अस्ति सत्यव्रतः। सः सत्यमेव जीवनलक्ष्यं विधाय जीवननिर्वहणं कुर्वन् अस्ति वै इति वयं प्रथमपङ्क्तवेव पठितवन्तः कथायाः आदौ। इदानीम् एवम् अस्ति। तदनन्तरं दिव्यपुरुषः कश्चित् दिव्यपुरुषः प्रदेशम् इत्युक्ते राजभवनं स्वरोचिभिः अलञ्चकार। अलञ्चकार इत्युक्ते अलङ्कृतवान् एतदपि लिट्लकारः। स्वरोचिभिः रोचि इत्युक्ते प्रकाशः इत्यर्थः। प्रभा इत्युक्ते स्वप्रभया तत्र तस्य दर्शनम् अभवत् इत्यर्थः। ते सर्वे महापुरुषाः खलु तेषां दिव्यशक्तिः भवति अतः तेषां काचित् प्रभा भवति। अत्र स्वरोचिभिः रोचि इत्युक्ते प्रभा इत्यर्थः प्रकाशः। स्वरोचिभिः अलञ्चकार अलङ्कृतवान् इत्यर्थः। तं दृष्ट्वा प्रभुः अपृच्छत्। तं दृष्ट्वा एषः महाराजा सत्यव्रतः पृच्छति अयि भोः को भवान् कः भवान् किमर्थं गच्छति इति। महाराजा धनं गतं त्यागोऽपि गतः सदाचारोऽपि नास्ति कीर्तिरपि निर्गता। अत्र पृच्छतु सः किमर्थं गच्छति इति प्रश्ने सति महाराजा धनं गतम् अस्य अर्थः ज्ञायते खलु। आदौ धनलक्ष्मीः गतवती अतः धनं गतं त्यागोऽपि गतः द्वितीयवारं त्यागः गतः तृतीयवारं सदाचारोऽपि नास्ति सोऽपि निर्गतः अस्ति चतुर्थवारं कीर्तिः अपि निर्गता इतः राजभवा निर्गता अतः सत्यनामकेन मया तन्नाम अयम् एषः सत्यनामकः एतस्य नाम सत्यः सत्यम् इत्युक्ते सत्यवचनम् इति सत्यनामकेन मया अत्र किमर्थं स्थातव्यम् एते सर्वे न सन्ति धनं नास्ति त्यागः नास्ति सदाचारः नास्ति कीर्तिः नास्ति मया किमर्थम् अत्र स्थातव्यम् किमर्थम् अत्र अहं तिष्ठामि एकाकी भूत्वा कथं वसेयम् अत्र कथमहं वासं कुर्याम् वसेय विधिलिङ्गलकारः वसेत् वसेतां वसेयुः इति वसेयम् इति उत्तमपुरुष अहं कथम् अत्र वासं कुर्याम् कर्तुं शक्नोमि अतः मामपि गन्तुम् अनुजानीहि ममापि कृपया अनुमतिं ददातु अनुजानीहि इत्युक्ते अनुमन्यताम् इति सः पुरुषः उक्तवान्। कः पुरुषः उक्तवान् सत्यनामकः इति यः अस्ति सः उक्तवान्। इदानीं वयं दृष्टवन्तः धनं त्यागः सदाचारः कीर्तिः एतच्च सत्यम् एषः पुरुषः उक्तवान्। अग्रे किम् अभवत् इति अहं कथम् एकाकी अत्र वसेयं ममापि अनुमतिं ददातु इति सः पृष्टवान्। अग्रे किम् महाराजः ससम्भ्रमं तस्य पुरुषस्य पादयोः पतित्वा मामा त्वं मा याहि अहं त्वां न अनुमन्ये
त्वदृते जीवितुं नाहं शक्नोमि, मास्तु धनं, मास्तु त्यागः, मास्तु सदाचारः, मास्तु कीर्तिः, परन्तु त्वां विना मम जीवितमेव निष्फलं भवेत्, नाहं कदापि त्वां जहामि, कृपया त्वं तिष्ठ इति प्रार्थयामास। कृपया त्वम् अत्रैव तिष्ठ इति। एवं स्मरामः। धनलक्ष्मीः गता, त्यागः गतः, सदाचारः गतः, कीर्तिः गतः, सत्यं सत्यं यदा इदानीं प्रस्थितं तदा महाराजस्य किञ्चित् भीतिः। सः किं वदति महाराजः? ससम्भ्रमम्। वस्तुतः ससम्भ्रमम् इत्युक्ते किं कर्तव्यमिति न ज्ञायते। गडिबिडि इति वदामः खलु, सम्भ्रम। कन्नडभाषया सम्भ्रम इत्युक्ते सन्तोषः इत्यर्थः। कन्नडभाषायां विवाहसम्भ्रमः, कश्चन गृहे कार्यक्रमः भवति चेत् सन्तोषः इत्यर्थे उपयुज्यते। किन्तु अत्र संस्कृते ससम्भ्रमम् इत्युक्ते किं कर्तव्यता, किं करणीयमिति किञ्चित् भीतिः इव। ससम्भ्रमं त्वरया तस्य पुरुषस्य पादयोः पतित्वा, तस्य पादयोः पतित्वा इत्युक्ते तं नमस्कृत्य इत्यर्थः। कं नमस्कृत्य? सत्यनामकः यः प्रस्थितः अस्ति तं नमस्कृत्य मामा त्वं मायाहि। मा इत्युक्ते मास्तु, मास्तु इत्यर्थः। मां निषेधे इति सूत्रं भवति संस्कृते। मा गच्छतु इत्युक्ते न गच्छतु इत्यर्थः। मा तथा न, मास्तु इति। त्वं मायाहि, मायाहि इत्युक्ते मास्तु। मा गच्छ इति मध्यमपुरुषः। मायाहि इत्युक्ते मा गच्छ। अहं त्वां न अनुमन्ये। त्वाम् इत्युक्ते भवन्तं न अनुमन्ये, भवतः गमनाय अङ्गीकारं न ददामि। पूर्वं चतुर्भ्यः अपि अस्तु गच्छन्तु इति सः अङ्गीकारं दत्तवान्। कः? महाराजः। कस्मै कस्मै? धनलक्ष्मीः, त्यागः, सदाचारः, कीर्तिः, सर्वेभ्यः सः अनुमतिं दत्तवान्। किन्तु अधुना त्वां न अनुमन्ये, त्वदृते जीवितुं नाहं शक्नोमि, मास्तु धनं, मास्तु त्यागः, मास्तु सदाचारः, मास्तु कीर्तिः, परन्तु त्वां विना मम जीवितमेव निष्फलं भवेत्, नाहं कदापि त्वां जहामि, कृपया त्वं तिष्ठ इति प्रार्थयामास। यदा यमेव राजभवनात् गन्तुम् उद्युक्तः, अधुना एषः नितरां दिग्भ्रान्तः। कः? सत्यव्रतः महाराजः। सः तस्य पादयोः पतित्वा, तन्नाम तं नमस्कृत्य तं विनयपूर्वकं प्रार्थयति, कृपया मागच्छतु, त्वं मायाहि, अहं भवतः गमनाय अनुमतिं न ददामि, न अनुमन्ये। मन्यते, मन्येते, मन्यन्ते, मन्यसे, मन्येते, मन्यद्वे, मन्ये, मन्यामहे, मन्यावहे, मन्यामहे। अनुमन्ये, अत्र न अनुमन्ये इति सवर्णदीर्घसन्धिः। न अनुमन्ये इत्युक्ते अनुमतिं न ददामि। त्वदृते, त्वदृते इत्युक्ते त्वद्विना इत्यर्थः। ऋते इत्युक्ते विना, भवन्तं विना। त्वदृते जीवितुं नाहं शक्नोमि, न अहं नाहं सवर्णदीर्घसन्धिः। त्वदृते, भवन्तं विना अहं जीवितुं न शक्नोमि। किमर्थम्? एतद् आदवेव उक्तमस्ति। सः सत्यजीवितं लक्ष्यीकृत्य जीवन् आसीत् सत्यव्रतमहाराजः। अतः त्वं विना अहं जीवितुं न शक्नोमि। मास्तु धनं, धनं गतमस्ति, धनं मास्तु, मास्तु त्यागः, त्यागः अपि मास्तु, मास्तु सदाचारः, तदपि सदाचारः अपि नावश्यकः, मास्तु कीर्तिः, मम कापि कीर्तिः नावश्यकी, परन्तु त्वां विना नाम सत्यं विना मम जीवितमेव निष्फलं भवेत्। तस्य जीवनलक्ष्यमेव किम् आसीत्? सत्यमासीत्। प्रथमवाक्ये एव वयं पठितवन्तः। अतः त्वां विना मम जीवितमेव निष्फलं, निष्फलम् इत्युक्ते फलरहितं भवेत्। अतः अहं नाहं कदापि त्वां जहामि। नाहम्, अहं न, अहं न कदापि,
नेवर् इति वदामः किल, सर्वथा त्वां जहामि, कदापि त्वाम् अहं न जहामि। जहामि इत्युक्ते त्यजामि इत्यर्थः। अत्र मया न लिखितम्, अत्र कठिनपदार्थे त्वदृते त्वद्विना इति। जहामि इत्युक्ते त्यजामि, भवन्तं कदापि अहं न त्यजामि इत्यर्थः। अहं सत्येन विना भवन्तं न त्यजामि, कृपया त्वं तिष्ठ इति प्रार्थयामास। कृपया भवान् अत्रैव तिष्ठतु इति सः प्रार्थयामास, प्रार्थनां कृतवान्। लिट् लकार एतत् बहुवारम् आगतं। प्रार्थनां कृतवान्, प्रार्थनाम् इति अर्थः। एतावता धनलक्ष्मीः गता आसीत्। त्यागः, धनं, कीर्तिः, अयं पञ्चमः सत्यमिति आसीत्। चतुर्णां कृतेपि राजा अनुमतिं दत्तवान्, अस्तु गच्छन्तु इति। किन्तु यदा पञ्चमः सत्य नामकः यदा गतः, सः किं प्रार्थितवान्? तस्य पादयोः पतित्वा, सर्वथा एवं न करोतु, कदापि अहं भवतः अनुमतिं न ददामि, भवान् कृपया अत्रैव तिष्ठतु, नाहं कदापि त्वां जहामि, कदापि सर्वथा भवन्तं त्यक्तुम् अहं न इच्छामि। न जहामि इत्युक्ते न इच्छामि, कृपया त्वम् अत्रैव तिष्ठ इति सः प्रार्थनां कृतवान्। महाराजं प्रति प्रसन्न सत्यनामकः दिव्यपुरुषः तथा इत्युक्त्वा भवनं पुनः प्राविशत्। सपदि पुत्र सत्यनामकः, पुत्र सत्यनामकः इत्येवं पृच्छन्तः धन, कीर्ति, त्याग, सदाचाराः राजभवनं प्रति समाजग्मुः। तदा महाराजः कथमिदं सपदि भवतां प्रत्यागमनम् इति पृष्टवान्। तदा धनलक्ष्मीः महाराजा सत्यम् अनुसृत्य तस्य चाश्रयं स्वीकृत्य धनलक्ष्मीः राराजते इति वदति। पठामः। महाराजं प्रति प्रसन्नः, यदा सत्यनामकं प्रति राजा पादयोः पतित्वा नमस्कृत्य अत्यन्तं विनयेन भवन्तं न त्यजामि, अत्रैव तिष्ठतु इति प्रार्थितवान्। तदा सत्यनामकः दिव्यपुरुषः तथा इत्युक्त्वा, तथा इति उक्त्वा, तथा इत्युक्ते अस्तु, ओके इति, वयम् ओके इति वदामः किल, तथा अस्तु इति। तथा इति उक्त्वा, तथा इति तथेति इति गुणसन्धिः भवति। इति उक्त्वा इत्युक्त्वा इति यण्सन्धिः भवति। तथे इत्युक्त्वा भवनं पुनः प्राविशत्। सः बहिः न गतवान्, यतः महाराजः अङ्गीकारं न दत्तवान्। सः पुनः वापस् भवनं प्राविशत्। प्राविशत् इत्युक्ते लङ्लकारः, प्रविष्टवान् इत्यर्थः। अविशत्, प्राविशत्। सपदि कुत्र सत्यनामकः, कुत्र सत्यनामकः इत्येवं पृच्छन्तः ते सर्वे चिन्तयन्तः आसन्। धनं, त्यागः, कीर्तिः, सदाचारः अस्माकं पृष्ठतः एव सत्यः अपि आगच्छति इति ते निरीक्षमाणा आसन्, किन्तु नागतः एव। अतः ते सर्वे कुत्र सत्यः, कुत्र सत्यनामकः, कुत्र सत्यनामकः इत्युक्ते सत्यमिति यस्य नाम सः सत्यनामकः इति पृच्छन्तः ते सर्वे प्रत्यागताः, वापस् आगतः। धन, कीर्ति, त्याग, सदाचाराः राजभवनं प्रति समाजग्मुः। समाजग्मुः इत्युक्ते प्रत्यागताः इत्यर्थः। जगाम, जग्मतुः, जग्मुः इति लिट्लकारः। गच्छति इति क्रियापदस्य लिट्लकार जगाम इति। समागच्छति इत्यस्य लिट्लकारः समाजगाम इति। समागच्छन्ति इत्यस्य समाजग्मुः इत्युक्ते वापस् ते प्रत्यागताः इत्यर्थः। के प्रत्यागताः? धनं, कीर्तिः, त्यागः, सदाचारः, ते सर्वे वापस् प्रत्यागतः। तदा महाराजः तस्य आश्चर्यं,
कथमिदं सपदि सपदि इत्युक्ते तत्क्षणं शीघ्रम् इत्यर्थः। सपदि भवतां प्रत्यागमनम् इति पृष्टवान्। कः पृच्छति? राजा पृच्छति। कथं भवन्तः एककाले मिलित्वा एवम् आगच्छन्ति इति पृष्टवान्। तदा धनलक्ष्मीः वदति, महाराजा सत्यम् अनुसृत्य तस्य च आश्रयं स्वीकृत्य धनलक्ष्मीः राराजते। सत्यम् अनुसृत्य धनलक्ष्मीः सर्वदा सत्येन सहैव तिष्ठति। सत्यम् अनुसृत्य तस्य आश्रयं स्वीकृत्य तस्य आश्रये एव तिष्ठति धनलक्ष्मी राराजते इति सा वदति। अवदत्। का अवदत्? धनलक्ष्मीः अवदत्। किमिति अवदत्? सत्यम् अनुसृत्य तस्य आश्रयं स्वीकृत्य सा राजते इति अवदत्। इदानीम् अस्माकम् एतस्य इतोपि कथायाः कश्चन भागः अस्ति। अद्य वयं प्रश्नोत्तरनिमित्तम् अवशिष्टसमयं कल्पयामः, अन्यथा बहु विलम्बः भविष्यति। इतोपि किञ्चिदस्ति। कथायाः अनुवर्तनम् अग्रिमकक्षायां करिष्यामः। कृपया इदानीं कोऽपि प्रश्नः अस्ति चेत् अथवा किमपि वक्तुम् इच्छन्ति चेत् भवन्तः प्रष्टुमर्हन्ति इति अहं निवेदयामि छात्रान्। मम छात्रमित्राणि निवेदयामि, किमपि प्रष्टुम् इच्छन्ति चेत् पृच्छन्तु इति। नमस्ते भगिनी। श्रूयते, दृश्यते? नमस्ते। हा भगिनी, अहं भवत्याः अनुमत्या किमपि वक्तुम् इच्छामि भगिनी। हा उच्यताम्। एतत् सम्बद्धं, पाठसम्बद्धम्। आं भगिनी, आं भगिनी, निश्चयेन। एषा कथा महाभारते शान्तिपर्वणि भीष्मेण युधिष्ठिराय कथिता भगिनी। ये शीर्षक अस्ति किल भगिनी, सत्यं नास्ति परो धर्म। एतस्य पूर्णं श्लोकं भवत्याः अनुमत्या अहं पठामि वा भगिनी? हा, पठतु। सत्यं नास्ति परो धर्मो नानृतात् पातकं परम् स्थितिर्हि सत्यं धर्मस्य तस्मात् सत्यं न लोपयेत्। कन्नड भाषायाम् अनुवाद पठामि वा भगिनी? हा, पठतु। कुत्र अस्ति तद्? महाभारते शान्तिपर्वणि मध्ये अस्ति। कन्नड भाषया भवती यत् पठति तद् कुत्र अस्ति इति? अहं मम पुस्तके लिखामि भगिनी, पूर्वमेव बहुकालपूर्वं लिखामि भगिनी। अस्तु, शीघ्रं शीघ्रम् उच्यताम्, अन्येषामपि अवसरं दद्मः। ಸತ್ಯಕ್ಕಿಂತಲೂ ಪರಮ ಧರ್ಮವಿಲ್ಲ, ಸುಳ್ಳಿಗಿಂತ ಪರಮ ಪಾತಕವಿಲ್ಲ. ಸತ್ಯವೇ ಧರ್ಮದ ಸ್ಥಿತಿಯು, ಆದುದರಿಂದ ಸತ್ಯವನ್ನು ಎಂದೂ ಲೋಪಗೊಳಿಸಬಾರದು ಎಂದು ಭೀಷ್ಮಾಚಾರ್ಯರು ಯುಧಿಷ್ಠಿರನಿಗೆ ಹೇಳಿದರು. बहु उत्तमं भगिनी। अत्र वस्तुतः अस्यां कथायामपि सः श्लोकः न दत्तः। सत्यान् नास्ति परो धर्मः इति तावदेव पूर्णश्लोकम् अस्ति भगिनी महाभारतमध्ये। समीचीनम्, उत्तमं। हा, धन्यवादः भगिनी। अन्यः प्रश्नः अस्ति वा? नमस्ते। नमस्ते। श्रूयते वा? श्रूयते श्रूयते। तत्र एकः शब्दः अस्ति, आश्चर्यमग्नो महाराजः इति। आश्चर्यमग्नः इति बहुव्रीहि समासः वा? आश्चर्यमग्नः, हा, आश्चर्यमग्नः, आम्, सप्तमी तत्पुरुषः इति वक्तुं शक्यते। आश्चर्ये मग्नः यस्य सः न तथा न भवति। आश्चर्ये मग्नः, कूपे पतितः इति इद्वत् सप्तमी तत्पुरुष वक्तुं शक्यते इति भाति। आश्चर्ये मग्नः। आम्। धन्यवादः। धन्यवादः। नमस्ते। नमस्ते। अङ्गीचकार इंग्लिश किमर्थम्? इंग्लिश मध्ये अहम् इंग्लिश एक्स्पर्ट् नास्मि। सः किं
कोशमे नास्ति, कोशमे अङ्गीकृतवान् नास्ति। अङ्गीकृतवान् इत्यस्य किं वदामः झटिति? ओके ओके इति तस्य भावः इति, अस्तु इति। अस्तु, ओके, हम्म, धन्यवादः। हा, And अङ्गीकृतवान्। यथा अग्रीड इति। अग्रीड, ओ हा, थैंक यू। यथेच्छम इज इट समस्तपदं? यथा इच्छम यथा अव्ययी यथा इच्छा, यथेच्छम् इति, यथेच्छम् इच्छति। अव्ययी हा, तद् यथेच्छं यथा यथा भवति तद् अव्ययवत् कार्यं करोति। तद्विषये किञ्चित् कदाचित् कक्ष्यान्तरे वयं चिन्तयामः अग्रे। अन्य प्रश्नः अस्ति वा? अत्र केऽपि बहु प्रश्नान् लिखितवन्तः। नमस्ते भगिनी, मम प्रश्नाः सन्ति। प्रथमः प्रश्नः अस्ति, तत्र निष्क्रान्तः इति पदस्य तु निः अधिकं तत्र क्रम एव धातु अस्ति वा? हा, भवितुमर्हति महोदय। एतत् एकैकपदस्य तु प्रकृतिप्रत्ययविषये अस्यां कक्षायां तेन रूपेण न दृष्टं। परन्तु आमां निर्गतः एव। आमां, तत्र उपसर्गः अस्ति, निस् इति उपसर्गः, तदनन्तरं षत्वं भवति, निष्क्रान्तः, निष्क्रमणम् इत्यादिकं भवति खलु, निष्क्रान्तः। अस्तु। द्वितीयः प्रश्नः अस्ति, तद्ऋते, तत्र ऋते पदस्य अर्थः तु? ऋते इत्युक्ते विना इत्यर्थः। ऋते विना, वितौट्। ऋ धातु अर्थः तु गच्छति एव न, गम्। ऋ धातु न महोदय, ऋते इत्युक्ते तत्र अव्ययं, तद्ऋते, तस्तेन विना। अस्तु। अनन्तरं जानीहि, तत्र तु लोट् लकारः अस्ति, जानातु एव प्रथमपुरुषः अस्ति वा? तत्र महोदय जानाति इति क्रियापदम् अस्ति खलु, तद् उभयपदी अस्ति। जानाति, जानीते उभयपदी अस्ति तत् क्रियापदम्। यदा तदर्थम् अनुजानीहि इति अस्ति। आम्, अत्र तु जतु एव लोट् लकारः अस्ति। अनु इति उपसर्गः। अहं जानामि, तत्र तु जानातु एव प्रथमपुरुष एकवचनम् अस्ति वा? जानीहि, तत्र तु मध्यमपुरुषः अस्ति वा? मध्यम अनुजानीहि तन्नाम आत्मनेपदी क्रियापदस्य लोट् लकारे मध्यमपुरुष एकवचनम्। आत्मनेपदी? आमां, जानाति इति क्रियापदमस्ति खलु, तद् उभयपदी। आम्, जानाति इत्यपि अस्ति, जानीते इत्यपि अस्ति। जानीहि पदस्य तु प्रथमपुरुष भवेत्, जानातु एव किल? तद् यदि जानाति इति अस्ति चेत्, जानाति, जानीतः, जानन्ति इति परस्मैपदी क्रियापदं चेत् लोट् लकारे जानातु इति क्रियापदं भवति। इदं जानीते आत्मनेपदी क्रियापदरूपस्य, यथा देहि इति भवति खलु, याहि, देहि, तद्वत् अनुजानीहि। ददातु ददातु इति तु एतद् किल, किं प्रथम एकवचनम्, एतद् मध्यमपुरुष एकवचनम्। अहं तु जानामि। अस्तु, अहं न जानामि अवगन्तुं कन्विन्स् अभवत् वा न वा, मया न ज्ञातम्। मम प्रश्नः आसीत्, अत्र अस्यां कथायां तु नीहि पदस्य उपयोगं कृतम्, अतः मम प्रश्नः अस्ति, जानीहि तत् पद प्रथमः अस्ति जानातु एव किल? जानातु, जानीतां,
जानामि। न त्वं त्वं कृपया माम् अनुजानीहि इत्युक्ते कृपया त्वं मह्यम् अनुमतिं देहि इत्यर्थः। आम् आम् अस्तु भिन्नक्रमे राजादे तस्य पदस्य अर्थः एक्साक्ट् अर्थः कः अस्ति? कस्य अर्थः? कस्य? राजाते अस्मिन् स्लैड् मध्ये अस्ति अन्तिमपदं। राराजते इति वा? राजते तु शैन् अस्ति वा? हा, राजते राजा राजृदीप्तौ क्रियापदम्। तत्र तु कुतः हा, राराजते इति आधिक्येन राजते इति। आधिक्येन। अस्तु हा, अस्तु अस्तु भगिनि। अन्यः प्रश्नः अस्ति वा? अन्यथा कृपया अद्य वयं समापयामः। कोऽपि अस्ति चेत् पृच्छन्तु। मम एकः प्रश्नः अस्ति। भवतः नाम किम्? मम नाम अनुरागः। अनुरागः। हा, पृच्छतु। पङ्गुं लङ्घयते अर्थं किमस्ति? एतत् तु सुभाषितम् अस्ति। मूकं करोति वाचालं पङ्गुं लङ्घयते किम्? पङ्गुं तत्कृपातमहं वन्दे परमानन्दमाधवं। हा, पङ्गुं लङ्घयते गिरिमस्य अर्थं किमस्ति? किमस्ति? पङ्गुं लङ्घयते गिरिमस्य अर्थं किमस्ति? अर्थः कः अस्ति इति वा? पङ्गुः नाम कः? पङ्गुः नाम यः चलितुं न शक्नोति सः पङ्गुः। वस्तुतः सः भवतः प्रश्नः अस्यां कथायां नास्ति। अस्यां कथायां विद्यमानप्रश्नः प्रष्टव्याः अनुराग। किन्तु वदामि, मूकं करोति वाचालं पङ्गु, एतद् भगवद्गीतायां तत्र आरम्भादौ अस्ति। प्रार्थनाश्लोकाः भवन्ति। पङ्गुं लङ्घय, यः चलितुमपि न शक्नोति, यः सम्यक् चलितुं शक्नोति सः लङ्घनं करोति। लङ्घनं नाम जम्प् कर्तुं शक्नोति। यः चलितुमेव न शक्नोति सः कथं जम्प् करोति? किन्तु तादृशमपि जम्प् कारयितुं शक्नोति, तावती शक्तिः अस्ति इत्यर्थः अत्र। मूकं, यः मूकः अस्ति, वक्तुं न शक्नोति, तं वाचयति। सः वक्तुं यथा समर्थः भवति तथा करोति। यः चलितुं समर्थः नास्ति तमपि समर्थं कारयति। अतः तादृशं तत्कृपानिधिं वन्दे परमानन्दमाधवं। तादृशं कृपानिधिं, कृपा इत्युक्ते दयानिधिं, परमानन्दमाधवं परमकृष्णम् अहं न वन्दे, नमस्करोमि इति तस्य श्लोकस्य तात्पर्यं। भगवान् सर्वमपि कर्तुं समर्थः। वयं सर्वे सामान्य मनुष्याः किमपि कर्तुं न शक्नुमः। भक्षणं, निद्रा एतावदेव भवति, किन्तु भगवान् सर्वं करोति किल इति तात्पर्यम्। अवगतं वा? ज्ञातं वा? अस्तु, धन्यवादः। हा, अन्य कोऽपि अस्ति वा? वयम् अग्रिमकक्षायाम् अग्रिमसप्ताहे मेलिष्यामः इति अहं चिन्तयामि। इति मिलामः, पुनर्मिलामः। धन्यवादः। पुनर्मिलामः। धन्यवादः।